अथ 56 सर्गः। तद्दृष्ट्वा सुमहत्कर्म कृतम् वानरसत्तमैः क्रोधमाहारयामास युधि तीव्रमकम्पनः। क्रोधमूर्च्छितरूपस्तु धुन्वन् परमकार्मुकम् दृष्ट्वा तु कर्मशत्रूणाम् सारथिम् वाक्यमब्रवीत्। तत्रैव तावत्त्वरितो रथम् प्रापय सारथे। एते च बलिनो घ्नन्ति सुबहून् राक्षसान् रणे। एते च बलवन्तो वा भीमकोपाश्च वानराः। द्रुमशैलप्रहरणास्तिष्ठन्ति प्रमुखे मम। एतान्निहन्तुमिच्छामि समरश्लाघिनो ह्यहम्। एतैः प्रमथितम् सर्वम् रक्षसाम् दृश्यते बलम्। ततः प्रचलिताश्वेन रथेन रथिनाम् वरः। हरीनभ्यपतद्दूराच्छरजालैरकम्पनः। न स्थातुम् वानराः शेकुः किम् पुनर्योद्धुमाहवे। अकम्पनशरैर्भग्नाः सर्व एवाभिदुद्रुवुः। तान् मृत्युवशमापन्नानकम्पनशरानुगान् समीक्ष्य हनुमान् ज्ञातीनुपतस्थे महाबलः। तम् महाप्लवगम् दृष्ट्वा सर्वे ते प्लवगर्षभाः। समेत्य समरे वीराः संहृष्टाः पर्यवारयन्। व्यवस्थितम् हनूमन्तम् ते दृष्ट्वा प्लवगर्षभाः। बभूवुर्बलवन्तो हि बलवन्तमुपाश्रिताः। अकम्पनस्तु शैलाभम् हनूमन्तमवस्थितम्। महेन्द्र इव धाराभिः शरैरभिववर्षः। अचिन्तयित्वा बाणौघान् शरीरे पातितान् कपिः। अकम्पनवधार्थाय मनो दध्रे महाबलः। सप्रहस्य महातेजा हनूमान् मारुतात्मजः। अभिदुद्राव तद्रक्षः कम्पयन्निव मेदिनीम्। तस्याथ नर्दमानस्य दीप्यमानस्य तेजसा। बभूव रूपम् दुर्धर्षम् दीप्तस्येव विभावसोः। आत्मानम् त्वप्रहरणम् ज्ञात्वा क्रोधसमन्वितः शैलमुत्पाटयामास वेगेन हरिपुङ्गवः। गृहीत्वा सुमहाशैलम् पाणिनैकेन मारुतिः। सविनन्द्य महानादम् भ्रामयामास वीर्यवान्। ततस्तमभिदुद्राव राक्षसेन्द्रमकम्पनम्। पुरा हि नमुचिम् सङ्ख्ये वज्रेणेव पुरन्दरः। अकम्पनस्तु तद्दृष्ट्वा गिरिशृङ्गम् समुद्यतम्। दूरादेव महाबाणैरर्धचन्द्रैर्व्यदारयत्। तम् पर्वताग्रमाकाशे रक्षो बाणविदारितम्। विकीर्णम् पतितम् दृष्ट्वा हनूमान् क्रोधमूर्च्छितः। सोऽश्वकर्णम् समासाद्य रोषदर्पान्वितो हरिः। तूर्णमुत्पाटयामास महागिरिमिवोच्छ्रितम्। तम् गृहीत्वा महास्कन्धम् सोऽश्वकर्णम् महाद्युतिः। प्रगृह्य परया प्रीत्या भ्रामयामास संयुगे। प्रधावन्नुरुवेगेन बभञ्जतरसाद्रुमान्। हनूमान् परमक्रुद्धश्चरणैर्दारयन्महीम्। गजांश्च स गजारोहान् सरथान् रथिनस्तथा। जघान हनुमान् धीमान् राक्षसांश्च पदातिगान्। तमन्तकमिव क्रुद्धम् सद्रुमम् प्राणहारिणम्। हनूमन्तमभिप्रेक्ष्य राक्षसा विप्रदुद्रुवुः। तमापतन्तम् सङ्क्रुद्धम् राक्षसानाम् भयावहम्। तदर्शाकम्पनो वीरश्चुक्षोभचननाद च। स 14 निर्बिभेदमहावीर्यम् हनूमन्तमकम्पनः। स तथा विप्रकीर्णस्तु नाराचैश्रितशक्तिभिः। हनूमान् ददृशे वीरः प्ररूढ इव सानुमान्। विरराजमहावीर्यो महाकायो महाबलः। पुष्पिताशोकसङ्काशो विधूम इव पावकः। ततोऽन्यम् वृक्षमुत्पाट्य कृत्वा वेगमनुत्तमम्। शिरस्याभिजघानाशु राक्षसेन्द्रमकम्पनम्। स वृक्षेण हतस्तेन सक्रोधेन महात्मना। राक्षसो वानरेन्द्रेण पपात च ममार च। तम् दृष्ट्वा निहतम् भूमौ राक्षसेन्द्रमकम्पनम्। व्यथिता राक्षसाः सर्वे क्षितिकम्प इव द्रुमाः।
त्यक्तप्रहरणाः सर्वे राक्षसास्ते पराजिताः लङ्कामभियुस्त्रासाद्वानरैस्तैरभिद्रुताः ते मुक्तकेशाः सम्भ्रान्ता भग्नमाणाः पराजिताः भयाच्छ्रमजलैरङ्गैः प्रस्रवद्भिर्विदुद्रुवुः अन्योन्यम् ये प्रमथ्रन्तो विविशुर्नगरम् भयात् पृष्ठतस्ते तु सम्मूढाः प्रेक्षमाणा मुहुर्मुहुः तेषु लङ्काम् प्रविष्टेषु राक्षसेषु महाबलाः समेत्य हरयः सर्वे हनूमन्तमपूजयन् सोऽपि प्रवृद्धस्तान् सर्वान् हरीन् सम्प्रत्यपूजयत् हनूमान् सत्त्वसम्पन्नो यथार्हमनुकूलतः विनेदुश्च यथा प्राणम् हरयोजितकाशिनः चकृषुश्च पुनस्तत्र सप्राणानेव राक्षसान् सवीरशोभामभजन् महाकपिः समेत्य रक्षांसि निहत्य मारुतिः महासुरम् भीमममित्रनाशनम् विष्णुर्यथैवोरुबलम् च मुमुखे अपूजयम् देवगणास्तदा कपिम् स्वयम् च रामोऽतिबलश्च लक्ष्मणः तथैव सुग्रीवमुखाः प्लवङ्गमा विभीषणश्चैव महाबलस्तदा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 56 सर्गः।